उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधितदेव भवत्प्रभावादुद्यस्वयोध्यकलहा दिदिचा बभूवुः श्यामामृचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुला प्रतिययुत्स्वदुरोज कुम्भीं का त्वं मृगाक्षि विभजस्व सुधामिमामित्यारूढरागविवशान् अभियाचतो भून् विश्वस्यते मयि कथं कुलटास्मि दैत्या इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधाकलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाण पङ्क्तिप्रभेदविनिवेशितदेव दैत्या लीलाविलासगतिभिः समधाः सुधां ताम् अस्मास्वियं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वत समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्दपरिपीतसुधं यलावीः त्वत्तः सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेतमूर्च्छति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमिमथ मालिमुखान् जघन्त शक्रो जगान बलिजम्बवलान् सपाकान् शुष्कार्द्रदुष्करवदे नमुचौ चलूने फेनेन नारदगिरान्यरुणोरणं त्वम् योषा वपुर्धनुजमोहनमाहितं ते श्रुत्वा विलोकनकुतूहलवान् महेश भूतैः समं गिरिजया च गतः पदं ते स्तुत्वा ब्रवीदभिमथं त्वमथोतिरोधाः आरामसीमनि च कन्दुकघातलीलालोलायमाननयनां कमनीं मनोज्ञां त्वामेष वीक्ष विगलद्वसनां मनोभू वेगादनङ्गरिपुरङ्गसमालिलिङ्गाम् भूयोऽपि विद्रुवतीमुपधाव्य देवो वीर्यप्रमोक्षविकसत्परमार्थबोध त्वन्मानितस्तव महत्त्वमुवाच दैत्यै तत्तादृशस्त्वमव वातनिकेतनाथ।